గోవింద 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 గోవింద. శ్రీ గురుభ్యో నమః. హరి ఓం. యః ప్రాణతః ప్రాణతో నిమిషతః ప్రాణత ఇతి ప్రాణతః నిమిషతో మహిత్వా నిమిషత ఇతి నిమిషతః మహిత్వైకః మహిత్వేతి మహిత్వా ఏకైత్ ఇద్రాజా రాజా జగతః జగతో బభూవ బభూవేతి బభూవ య ఈశే ఈశే అస్య అస్య ద్విపదః ద్విపదశ్చతుష్పదః ద్విపద ఇతి ద్విపదః చతుష్పదః కస్మై చతుష్పద ఇతి చతుఃపదః కస్మై దేవాయ దేవాయ హవిషా హవిషా విధేమ విధేమేతి విధేమ ఉపయామ గృహీతోసి ఉపయామ గృహీత ఇత్యుపయామ గృహీతః అసి ప్రజాపతయే ప్రజాపతయే త్వా ప్రజాపతయ ఇతి ప్రజాపతయే త్వా జుష్టం జుష్టం గృహ్ణామి గృహ్ణామి తస్య తస్య తే తే ద్యౌః ద్యోర్మహిమా మహిమా నక్షత్రాణి నక్షత్రాణి రూపం రూపమాదిత్యః ఆదిత్యస్తే తే తేజః తేజస్తస్మై తస్మై త్వా మహిమ్నే మహిమ్నే ప్రజాపతయే ప్రజాపతయే స్వాహా ప్రజాపతయ ఇతి ప్రజాపతయే స్వాహేతి స్వాహా య ఆత్మదాః ఆత్మదా బలదాః ఆత్మదా ఇత్యాత్మదాః బలదా యస్య బలదా ఇతి బలదాః యస్య విశ్వే విశ్వ ఉపాసతే ఉపాసతే ప్రశిషం ఉపాసత ఇత్యుపాసతే ప్రశిషం యస్య ప్రశిషమితి ప్రశిషం యస్య దేవాః దేవా ఇతి దేవాః యస్య ఛాయా ఛాయామృతం అమృతం యస్య యస్య మృత్యుః మృత్యుః కస్మై కస్మై దేవాయ దేవాయ హవిషా హవిషా విధేమ విధేమేతి విధేమ ఉపయామ గృహీతోసి ఉపయామ గృహీత ఇత్యుపయామ గృహీతః అసి ప్రజాపతయే ప్రజాపతయే త్వా ప్రజాపతయ ఇతి ప్రజాపతయే త్వా జుష్టం జుష్టం గృహ్ణామి గృహ్ణామి తస్య తస్య తే తే పృథివీ పృథివీ మహిమా మహిమౌషధయః ఓషధయో వనస్పతయః వనస్పతయో రూపం రూపమగ్నిః అగ్నిస్తే తే తేజః తేజస్తస్మై తస్మై త్వా మహిమ్నే
महिम्ने प्रजापतये प्रजापतये स्वाहा प्रजापतय इति प्रजापतये स्वाहेति स्वाहा आ ब्रह्मन् ब्रह्मन् ब्राह्मणः ब्राह्मणो ब्रह्मवर्चसी ब्रह्मवर्चसी जायताम् ब्रह्मवर्चसीति ब्रह्मवर्चसी जायतामा अस्मिन् राष्ट्रे राजन्यः राजन्य इषव्यः इषव्यः शूरः शूरो महारथः महारथो जायताम् महारथ इति महारथः जायताम् दोग्ध्री धेनुः धेनुर्वोढा वोढा नड्वान् अनड्वानाशुः आशुः सप्तिः पुरन्ध्रिः पुरन्धिर्योषा योषा जिष्णुः जिष्णुरथेष्ठाः रथेष्ठाः सभेयः रथेष्ठा इति रथेस्थाः सभेयो युवा अस्य यजमानस्य वीरः वीरो जायताम् निकामेनः निकाम इति निकामे नः पर्जन्यः पर्जन्यो वर्षतु फलिन्यः फलिन्यो नः ओषधयः पच्यन्ताम् योगक्षेमो नः योगक्षेम इति योगक्षेमः नः कल्पतामिति कल्पताम् आक्रान् वाजी पृथिवीमग्निम् युजमकृतवाजी वाज्यर्वा आक्रान् वाजी वाज्यन्तरिक्षम् वायुम् युजमकृतवाजी वाज्यर्वा द्याम् वाजी वाज्या अग्रग्रस्त सूर्यम् युजमकृतवाजी वाज्यर्वा अग्निस्ते वाजिनयुङ्गनो अनुत्वा आरभे स्वस्ति मासं संपारय वायुस्ते ते वाजिनयुङ्गनो अनुत्वा आरभे स्वस्ति मासं संपारय आदित्यस्ते ते वाजिनयुङ्गनो अनुत्वा आरभे स्वस्ति
स्वस्ति मासं सम्पारय पारय प्राणधृग् प्राणधृगसि प्राणधृगिति प्राणधृग् असि प्राणं मे प्राणमिति प्राणं मे दृगुंह व्यानधृग् व्यानधृगसि व्यानधृगिति व्यानधृग् असि व्यानं मे व्यानमिति व्यानं मे दृगुंहापानधृग् अपानधृगसि अपानधृगित्यपानधृग् अस्य अपानं मे अपानमित्यपानं मे दृगुंह चक्षुः चक्षुरसि असि चक्षुः चक्षुर्मयि मयि देहि श्रोत्रमसि असि श्रोत्रं मयि देह्यायुः आयुरसि अस्यायुः आयुर्मयि देहीति देहि बीजं वष्टा पर्जन्यः पक्ता सस्यगुं सुपिप्पला ओषधयः सुपिप्पला इति सुपिप्पलाः ओषधयः स्वधिचरणेति अधिचरणा इयगुं सोपसदनोऽग्निः सोपसदन इति उपसदनः स्वध्यक्षमन्तरिक्षम् स्वध्यक्षमिति अध्यक्षम् अन्तरिक्षगुं सुपावः पवमानः सुपाव इति सुपावः पवमानः सोपस्थानाद्यौः सोपस्थानेति सोपस्थानाद्यौः शिवमसौ तपन् यथा पूर्वमहोरात्रे यथा पूर्वमिति यथा पूर्वम् अहोरात्रे पञ्चदशिनः अहोरात्रे इत्यहः रात्रे पञ्चदशिनोऽर्धमासाः पञ्चदशिन इति पञ्चदशिनः अर्धमासास्त्रिगुंशिनः अर्धमासा इत्यर्धमासाः त्रिगुंशिनो मासाः क्लुप्ताः ऋतवः शान्तः संवत्सर इति संवत्सरः आग्नेयोऽष्टाकपालः अष्टाकपालः सौर्यः अष्टाकपाल इत्यष्टाकपालः सौम्यश्चरुः सावित्रः सावित्रोऽष्टाकपालः अष्टाकपालः पौष्णः अष्टाकपाल इत्यष्टाकपालः पौष्णश्चरुः चरुरौद्रः रौद्रश्चरुः चरुरग्नये वैश्वानराय द्वादशकपालः द्वादशकपालो मृगाखरे द्वादशकपाल इति द्वादशकपालः मृगाखरे यदि मृगाखर इति मृगा आखरे
यदि नागच्छेत् आगच्छेदग्नये आगच्छेदित्यागच्छेत् अग्नये गुंहोमुचे अगुंहोमुचेष्टाकपालः अगुंहोमुच इत्यगुंहः मुचे अष्टाकपालः सौर्यम् अष्टाकपाल इत्यष्टाकपालः सौर्यम् पयः पयो वायव्यः वायव्य आज्यभागः आज्यभाग इत्याज्य भागः अग्नये गुंहोमुचे अगुंहोमुचेष्टाकपालः अगुंहोमुच इत्यगुंहः मुचे अष्टाकपाल इन्द्राय अष्टाकपाल इत्यष्टाकपालः इन्द्राय गुंहोमुचे अगुंहोमुच एकादशकपालः अगुंहोमुच इत्यगुंहः मुचे एकादशकपालो मित्रावरुणाभ्याम् एकादशकपाल इत्येकादशकपालः मित्रावरुणाभ्यामा गोमुग्भ्याम् मित्रावरुणाभ्यामिति मित्रावरुणाभ्याम् आगोमुग्भ्याम् पयस्या आगोमुग्भ्यामित्यागोमुग्भ्याम् पयस्या वायो सावित्रः वायो सावित्र आगोमुग्भ्याम् वायो सावित्र इति वायो सावित्रः आगोमुग्भ्याम् चरुः आगोमुग्भ्यामित्यागोमुग्भ्याम् चरुरश्विभ्याम् अश्विभ्यामागोमुग्भ्याम् अश्विभ्यामित्यश्विभ्याम् आगोमुग्भ्याम् धानाः आगोमुग्भ्यामित्यागोमुग्भ्याम् धाना मरुद्भ्यः मरुद्भ्य एनोमुग्भ्यः मरुद्भ्य इति मरुद्भ्यः एनोमुग्भ्यः सप्तकपालः एनोमुग्भ्य इत्येनोमुग्भ्यः सप्तकपालो विश्वेभ्यः सप्तकपाल इति सप्तकपालः विश्वेभ्यो देवेभ्यः देवेभ्य एनोमुग्भ्यः एनोमुग्भ्यो द्वादशकपालः एनोमुग्भ्य इत्येनोमुग्भ्यः द्वादशकपालोऽनुमत्यै द्वादशकपाल इति द्वादशकपालः अनुमत्यै चरुः अनुमत्याय इत्यनुमत्यै चरुरग्नये अग्नये वैश्वानराय वैश्वानराय द्वादशकपालः द्वादशकपालोऽद्यावा पृथिवीभ्याम् द्वादशकपाल इति द्वादशकपालः द्यावा पृथिवीभ्यामगुंहोमुग्भ्याम् द्यावा पृथिवीभ्यामिति द्यावा पृथिवीभ्याम् अगुंहोमुग्भ्याम् दिक्पालः अगुंहोमुग्भ्यामित्यगुंहोमुग्भ्याम् दिक्पाल इति द्विकपालः अग्नये समनमत् अनमत् पृथिव्यै पृथिव्यै समनमत् अनमद्यथा यथाग्निः अग्निः पृथिव्या पृथिव्या समनमत् समनमदेवम् समनमदिति समनमत् एवं मह्यम् भद्राः भद्राः सन्नतयः सन्नतयः सन्नतय इति सन्नतयः
सन्नमन्तु नमन्तु वायवे वायवे समनमत् अनमदन्तरिक्षाय अन्तरिक्षाय समनमत् अनमद्यथा यथा वायुः वायुरन्तरिक्षेण अन्तरिक्षेण सूर्याय सूर्याय समनमत् अनमद्दिवे दिवे समनमत् अनमद्यथा यथा सूर्यः सूर्यो दिवा दिवा चन्द्रमसे चन्द्रमसे समनमत् अनमन्यक्षत्रेभ्यः नक्षत्रेभ्यः समनमत् अनमद्यथा यथा चन्द्रमाः चन्द्रमा नक्षत्रैः नक्षत्रैर्वरुणाय वरुणाय समनमत् अनमदभ्यः अभ्यः अभ्य इत्यद्भ्यः समनमत् अनमद्यथा यथा वरुणः वरुणोद्भिः अद्भिः साम्ने अद्भिरित्यद्भिः साम्ने समनमत् अनमद्ऋचे ऋचे समनमत् अनमद्यथा यथा सामर्चा ऋचा ब्रह्मणे ब्रह्मणे समनमत् अनमत्क्षत्राय क्षत्राय समनमत् अनमद्यथा यथा ब्रह्म ब्रह्मक्षत्रेण क्षत्रेण राज्ञे राज्ञे समनमत् अनमद्विषे विशेषं समनमत् अनमद्यथा यथा राजा राजा विशारथाय रथाय समनमत् अनमदश्वेभ्यः अश्वेभ्यः समनमत् अनमद्यथा यथा रथः रथोऽश्वैः अश्वैर्भूपतये प्रजापतये प्रजापतय इति प्रजापतये समनमत् अनमद्भूतेभ्यः भूतेभ्यः समनमत् अनमद्यथा यथा प्रजापतिः प्रजापतिर्भूतैः प्रजापतिरिति प्रजापतिः भूतैः समनमत् समनमदेवम् समनमदिति समनमत् एवं मह्यं भद्राः भद्राः सन्नतयः सन्नतयः सन्नतय इति सन्नतयः सन्नमन्तु नमन्त्विति नमन्तु ये ते पन्थानः पन्थानः सवितः सवितः पूर्व्यासः पूर्व्यासो रेणवः अरेणवो वितताः वितता अन्तरिक्षे वितता इति वितताः अन्तरिक्ष इत्यन्तरिक्षे तेभिर्नः नो अद्य पथिभिः पथिभिः सुगेभिः पथिभिरिति पथिभिः सुगेभिरक्षा सुगेभिरिति सुगेभिः रक्षा च नः नो अधि च देव देव ब्रूहि ब्रूहीति ब्रूहि
नमोऽग्नये अग्नये पृथिवीक्षिते पृथिवीक्षिते लोकस्पृते पृथिवीक्षित इति पृथिवीक्षिते लोकस्पृते लोकम् लोकस्पृत इति लोकस्पृते लोकमस्मै अस्मै यजमानाय यजमानाय देहि देहि नमः नमो वायवे वायवेऽन्तरिक्षक्षिते अन्तरिक्षक्षिते लोकस्पृते अन्तरिक्षक्षित इत्यन्तरिक्षक्षिते लोकस्पृते लोकम् लोकस्पृत इति लोकस्पृते लोकमस्मै अस्मै यजमानाय यजमानाय देहि देहि नमः नमः सूर्याय सूर्याय दिवीक्षिते दिवीक्षिते लोकस्पृते दिवीक्षित इति दिवीक्षिते लोकस्पृते लोकम् लोकस्पृत इति लोकस्पृते लोकमस्मै अस्मै यजमानाय यजमानाय देहि देहीति देहि यो वै वा अश्वस्य अश्वस्य मेध्यस्य मेध्यस्य शिरः शिरो वेद वेद शीर्षण्वान् शीर्षण्वान् मेध्यः शीर्षण्वानिति शीर्षण्वान् मेध्यो भवति भवत्युषाः उषा वै वा अश्वस्य अश्वस्य मेध्यस्य मेध्यस्य शिरः शिरः सूर्यः सूर्यश्चक्षुः चक्षुर्वातः वातः प्राणः प्राणश्चन्द्रमाः प्राण इति प्राणः चन्द्रमा श्रोत्रम् श्रोत्रम् दिशः दिशः पादाः पादा अवान्तरदिशाः अवान्तरदिशाः पर्शवः अवान्तरदिशा इत्यवान्तरदिशाः पर्शवोः रात्रे अहोरात्रे निमेषः अहोरात्रे इत्यः रात्रे निमेषोऽर्धमासाः निमेष इति निमेषः अर्धमासाः पर्वाणि अर्धमासा इत्यर्धमासाः पर्वाणि मासाः मासाः सन्धानानि सन्धानान्युतवः सन्धानानीति सन्धानानि ऋतवोऽङ्गानि अङ्गानि संवत्सरः संवत्सर आत्मा संवत्सर इति संवत्सरः आत्मा रश्मयः रश्मयः केशाः केशा नक्षत्राणि नक्षत्राणि रूपम् रूपम् तारकाः तारका अस्तानि अस्तानि नभः नभो मागुंसानि मागुंसान्योषधयः ओषधयो लोमानि लोमानि वनस्पतयः वनस्पतयो बालाः बाला अग्निः अग्निर्मुखम् मुखम् वैश्वानरः वैश्वानरो व्यात्तम् व्यात्तगुं समुद्रः
व्यातमिति वि आत्तम् समुद्र उदरम् उदरमन्तरिक्षम् अन्तरिक्षम् वायुः वायुर्द्यावा पृथिवी द्यावा पृथिवी आण्डौ द्यावा पृथिवी द्यावा पृथिवी आण्डौ ग्रावा ग्रावा शेपः शेपः सोमः सोमो रेतः रेतो यत् यज्जञ्जभ्यते जञ्जभ्यते तत् तद्वि विद्योतते द्योतते यत् यद्विधूनुते विधूनुते तत् विधूनुत इति विधूनुते तत्स्तनयति स्तनयति यत् यन्मेहति मेहति तत् तद्वर्षति वर्षति वाग् वागेव एवास्य अस्य वाग् वागः अहर्वै वा अश्वस्य अश्वस्य जायमानस्य महिमा महिमा पुरस्तात् पुरस्ताज्जायते जायते रात्रिः रात्रिरेनम् एनम् महिमा महिमा पश्चात् पश्चादनु अनुजायते जायत एतौ एतौ वै वै महिमानौ महिमानावश्वम् अश्वमभितः अभितः संबभूवतुः बभूवतुर्हयः हयो देवान् देवानवहत् अवहरर्वा अर्वासुरान् असुरान् वाजी वाजी गन्धर्वान् गन्धर्वानश्वः अश्वो मनुष्यान् मनुष्यान् समुद्रः समुद्रो वै वा अश्वस्य अश्वस्य योनिः योनिः समुद्रः समुद्रो बन्धुः बन्धुरिति बन्धुः गीर्भिर्यततो न ऊनमाप्यायय हरिभो वर्धमानः यदा सोदृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधदे स्याम ब्रह्म प्रावादिष्मदन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः ये पन्थानः पन्थानस्ते ये ते पन्थानः ते पन्थानः पन्थानस्ते ते पन्थानः सवितः सवितः पन्थानस्ते ते पन्थानः सवितः पन्थानः सवितः सवितः पन्थानः पन्थानः सवितः पूर्व्यासः पूर्व्यासः सवितः पन्थानः पन्थानः सवितः पूर्व्यासः सवितः पूर्व्यासः पूर्व्यासः सवितः सवितः पूर्व्यासो रेणवो रेणवः सूर्यासः सवितः सवितः सूर्यासो रेणवः सूर्यासो रेणवो रेणवः सूर्यासः सूर्यासो रेणवो वितता वितता अरेणवः सूर्यासः सूर्यासो रेणवो वितता
रेणवो वितता वितता अरेणवो रेणवो वितता अन्तरिक्षेऽन्तरिक्षे वितता अरेणवो रेणवो वितता अन्तरिक्षे वितता अन्तरिक्षेऽन्तरिक्षे वितता वितता अन्तरिक्षे वितता इति वितताः अन्तरिक्ष इत्यन्तरिक्षे तेभिर्नो नस्तेभिस्तेभिर्नो अद्याद्यनस्तेभिस्तेभिर्नो अद्य नो अद्याद्य नो नो अद्य पथिभिः नो अद्य पथिभिः अद्य पथिभिरद्याद्य पथिभिः सुगेभिः पथिभिरद्याद्य पथिभिः सुगेभिः पथिभिः सुगेभिः पथिभिः सुगेभिरक्ष रक्ष सुगेभिः पथिभिः सुगेभिरक्ष पथिभिरिति पथिभिः सुगेभिरक्ष रक्ष सुगेभिः च रक्ष सुगेभिरक्षा च सुगेभिरिति सुगेभिः रक्षा च रक्ष नो नश्च रक्ष च नः च नो नश्च च नो अध्यधिनश्च च नो अधि नो अध्यधिनो नो अधि चाधिनो नो अधि च चाध्यधि च देव चाध्यधि च देव च देव ब्रूहि देव च देव ब्रूहि देव ब्रूहि ब्रूहीति ब्रूहि नमोऽग्नये नमो नमोऽग्नये पृथिवीक्षिते नमोऽग्नये पृथिवीक्षिते अग्नये पृथिवीक्षिते अग्नये पृथिवीक्षिते लोकस्पृते पृथिवीक्षिते अग्नये पृथिवीक्षिते लोकस्पृते पृथिवीक्षिते लोकस्पृते पृथिवीक्षिते लोकस्पृते लोकस्पृते पृथिवीक्षिते लोकस्पृते लोकम् पृथिवीक्षित इति पृथिवीक्षिते लोकस्पृते लोकस्पृते लोकमस्मै लोकस्पृते लोकमस्मै लोकस्पृत इति लोकस्पृते लोकमस्मै लोकमस्मै यजमानायास्मै लोकमस्मै यजमानाय अस्मै अस्मै यजमानाय देहि अस्मै यजमानाय देहि यजमानाय देहि नमो देहि यजमानाय देहि नमः देहि नमो देहि नमो भायवे नमो देहि नमो भायवे नमो भायवे नमो भायवे अन्तरिक्षक्षिते भायवे नमो भायवे अन्तरिक्षक्षिते वायवे अन्तरिक्षक्षिते वायवे अन्तरिक्षक्षिते लोकस्पृते अन्तरिक्षक्षिते वायवे अन्तरिक्षक्षिते लोकस्पृते अन्तरिक्षक्षिते लोकस्पृते अन्तरिक्षक्षिते लोकस्पृते लोकस्पृते अन्तरिक्षक्षिते लोकस्पृते लोकम् अन्तरिक्षक्षित इत्यन्तरिक्षक्षिते लोकस्पृते लोकस्पृते
लोकस्मृते लोकमस्मा अस्मै लोकम् लोकस्मृते लोकस्मृते लोकमस्मै लोकस्मृत इति लोकस्मृते लोकमस्मा अस्मै लोकम् लोकमस्मै यजमानाय यजमानायास्मै लोकम् लोकमस्मै यजमानाय अस्मै यजमानाय यजमानायास्मा अस्मै यजमानाय देहि देहि यजमानायास्मा अस्मै यजमानाय देहि यजमानाय देहि देहि यजमानाय यजमानाय देहि नमो नमो देहि यजमानाय यजमानाय देहि नमः देहि नमो नमो देहि देहि नमः सूर्याय सूर्याय नमो देहि देहि नमः सूर्याय नमः सूर्याय सूर्याय नमो नमः सूर्याय दिवीक्षिते दिवीक्षिते सूर्याय नमो नमः सूर्याय दिवीक्षिते सूर्याय दिवीक्षिते दिवीक्षिते सूर्याय सूर्याय दिवीक्षिते लोकस्मृते लोकस्मृते दिवीक्षिते सूर्याय सूर्याय दिवीक्षिते लोकस्मृते दिवीक्षिते लोकस्मृते लोकस्मृते दिवीक्षिते दिवीक्षिते लोकस्मृते लोकम् लोकम् लोकस्मृते दिवीक्षिते दिवीक्षिते लोकस्मृते लोकम् दिवीक्षित इति दिवीक्षिते लोकस्मृते लोकम् लोकम् लोकस्मृते लोकस्मृते लोकमस्मा अस्मै लोकम् लोकस्मृते लोकस्मृते लोकमस्मै लोकस्मृत इति लोकस्मृते लोकमस्मा अस्मै लोकम् लोकमस्मै यजमानाय यजमानायास्मै लोकम् लोकमस्मै यजमानाय अस्मै यजमानाय यजमानायास्मा अस्मै यजमानाय देहि देहि यजमानायास्मा अस्मै यजमानाय देहि यजमानाय देहि देहि यजमानाय यजमानाय देहि देहीति देहि यज्ञाय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।